श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः। टीं 3 प्रति सर्वेषां स्वागतम्। नवरात्रिदिनेषु अद्य अष्टमं दिनम् अनुवर्तते। अद्य देव्याः अष्टमं स्वरूपं भवति महागौरी इति। गौरवर्णः इत्युक्तौ शुक्लवर्णः तादृशं धवलवर्णं स्वस्मिन् स्वरूपे रक्षयित्वा अंबिकारूपेण सा प्रकाशते अद्यतनस्वरूपे। पूर्वतनकथायाम् अस्माभिः सा भद्रकाले रूपेण अर्थात् कालरात्रिरूपेण रक्तबीजासुरस्य संहारं कृतवती इति दृष्टम्। तच्च स्वरूपं देव्याः कोशतः निष्पन्नमिति पूर्वं कथायामपि अस्माभिः दृष्टम्। अतः एव तस्याः देव्याः कौशिकी इति रूपम् उक्तम्। तस्याः एव अपरं नाम आसीत् कालरात्रिः इति। यदा च देव्याः तादृशं स्वरूपं दृश्यते तस्मिन् स्वरूपे कृष्णवर्णः दृश्यते। अतः एव सा कृष्णा इत्यपि उच्यते। रक्तबीजासुरस्य संहारार्थमेव तादृशं स्वरूपं विशेषेण देव्या धृतमासीत्। तादृशस्य राक्षसस्य संहारानन्तरं पुनः देवी स्वकीयं स्वरूपं धत्ते। आदौ अपि यदा शैलजारूपेण पर्वतप्रान्ते गङ्गायाः बहिः यदा आगता ततः पूर्वमपि देव्याः वर्णः कृष्णवर्णः आसीत्। कदाचित् अन्यपुराणानुसारम् उपहासार्थं महादेवः देवीं कृष्णवर्णाम् उपहसति। तस्य उपहासं सोढुम् अशक्ता देवी पार्वती ब्रह्माणमुद्दिश्य तपः आचरति। तत्र प्रत्यक्षीभूतः ब्रह्मा तं प्रतिवदति शुम्भासुरादीनां नाशार्थं त्वया अवतरणीयम् इति। अतः देवी गङ्गां प्रविशति। यदा सा गङ्गायाः बहिरागच्छति तस्याः स्वरूपं गौरवर्णेन विकसितं दृश्यते। तादृशी महती सा गौरी महागौरी महादेवस्य प्रमोदाय तादृशं स्वरूपं धरति। भद्रकाल्याः कालरात्रेः स्वरूपानन्तरमपि पुनः स्वकीयम् इदं धवलरूपं धरति इत्यत्र महागौरी स्वरूपं वयं पश्यामः। अन्यत्र कथायां रक्तबीजासुरस्य संहारानन्तरं शुम्भनिशुम्भौ उभावपि देव्याः उपरि युगपत् आक्रमणार्थम् आगच्छतः। तयोः आक्रमणकाले निशुम्भासुरस्य संहारार्थं यत् रूपं धरति तत् रूपं भवति निशुम्भः इति। नमो देव्यै महादेव्यै शिवायै सततं नमः। दैत्यसङ्घातनाशिन्यै चामुण्डायै नमो नमः। निशुम्भासुरः एवं शुम्भासुरः उभावपि अग्रजानुजौ देव्याः उपरि युगपदाक्रमणार्थम् आगच्छतः। देव्याः अपि इतराणि स्वरूपाणि काली शिवदूती इत्यादीनि स्वरूपाण्यपि तस्याः साहाय्यार्थम् आगच्छन्ति। निशुम्भासुरः बाणानां वर्षणमेव देव्याः उपरि करोति। परन्तु देवी स्वस्य दृष्ट्या एव सकलानामपि शस्त्राणां नाशनं करोति। यदा सः पाशुपदास्त्रं देव्याः उपरि क्षिपति तम् अस्त्रं देवी स्वस्य शक्त्यायुधेन नाशयति। देवी अपि चक्रं बाणं शूलम् इत्यादिभिः अनेकैः शस्त्रास्त्रैः तयोः उपरि आक्रमणं करोति। प्रथमतः निशुम्भः मूर्छां गच्छति। तदानीं शुम्भः आक्रमणं करोति। पुनः शुम्भस्य उपरि स्वस्य अस्त्राणि यदा क्षिपति सः मूर्छावस्थां गच्छति। तदानीं पुनः उत्थितः निशुम्भः देव्याः उपरि आक्रमणं करोति। तदानीं तस्य हृदये त्रिशूलं क्षिपति महागौरी। तेन त्रिशूलेन तस्य हृदयं खनितं भवति। सः असुरः भूमौ पतितः। यदा सः भूमौ पतितः तस्य हृदयात् अन्यदेकम् असुरस्वरूपं बहिरागच्छति। तदानीं झटिति महागौरी स्वस्य खड्गायुधेन तस्य शिरः कर्तयति। एवं रूपेण जगत्कण्टकस्य निशुम्भासुरस्य हननं कृतवती एषा देवी निशुम्भः इति स्वरूपेण अद्य प्रसिद्धा भवति। तादृशं निशुम्भः स्वरूपं महागौरी स्वरूपं च अद्य तिथौ महाष्टम्याम् अस्मान् सर्वान् प्रीशिष्ट इत्याशासे। धन्यवादः। पुनर्मिलामः।